श्री गुरुभ्यो नमः हरि ओम। श्रीमद् भागवतम कैंटो 7 द साइंस ऑफ गॉड चैप्टर 6 प्रह्लाद इंस्ट्रक्ट्स हिज डेमोनिक स्कूलमेट्स। प्रह्लाद उवाच कौमार आचरेत् प्राज्ञो धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म तदप्यद्रुवमर्तदम् यता हि पुरुषस्येह विष्णोपादोपसर्पणम् यदेश सर्वभूतानां प्रिय आत्मेश्वर सुहृते सुखम ऐन्द्रियकम दैत्या देह योगेन देहिनां सर्वत्र लभ्यते दैवाद यता दुःखम अयत्नतः तत्प्रयासो न कर्तव्यो यत आयुर्व्यय परम् न तथा विन्दते क्षेमं मुकुन्द चरणाम्बुजं ततो यतेत कुशलः क्षेमाय भवमाश्रितः शरीरं पौरुषं यावन् न विपद्येत पुष्कलम् पुंसो वर्षशतं ह्यायुस्तदर्थं चादितात्मनः निष्फलं यद् असौ रात्र्यां श्वेतेन्दं प्रापितस्तमः मुग्धस्य बाल्ये कैशोरे क्रीडतो याति विंशतिः झरया ग्रस्तदेहस्य यात्यकल्पस्य विंशतिः दुरापूरेण कामेन मोहेन च बलीयसा शेषं गृहेषु सक्तस्य प्रमत्तस्यापयातिः को गृहेषु पुमान् सक्तम् आत्मानम् अजितेन्द्रियः स्नेहपाशैर्दृढैर्बद्धम् उत्साहेत विमोचितुम् होन्वर्ततृष्णां विसृजेत् प्राणेभ्योऽपि य ईप्सितः यं क्रीणाद्यसु बिप्रेष्टैस्तस्करः सेवको वणीक् खतं प्रियाया अनुकम्पितायाः संगम रहस्यम रुचिरांश्च मंत्रान् सुहृत्सु तत्स्नेहसितशिशूणां खलाक्षराणां अनुरक्तचित्तः पुत्रान् स्मरंस्ता दुहित्रोर्हृदया प्रात्रोन् स्वस्रोर्वा पितरौ च धीनौ गृहान् मनोज्ञोरुपरिच्छधांश्च वृद्धिश्च कुल्या पशुभृत्यवर्गान् त्यजेत कोशस्कृदिवेहमानः खर्माणि लोभाद् अवितृप्तकामः औपस्त्यजैवं बहुमन्यमानः कथं विरज्येत धुरन्तमोहः कुटुम्बपोषाय वियन्निजायुर् न बुध्यतेऽर्थं विहतं प्रमत्तः सर्वत्र तापत्रयदुःखितात्मा निर्विद्यते न स्वकुटुम्ब रामः वित्तेषु नित्याभिनिविष्टचेता विद्वांश्च दोषं परवित्तहर्तुः
प्रेत्येह वाताप्यजितेन्द्रियस्तद् अशान्तकामो हरते कुटुम्भी। विद्वान् अपीत्तं तनुजा कुटुम्भम् पुष्णन् स्वलोकाय न कल्पते वै। यः स्वीयपारक्य विभिन्न भावस्थम प्रपद्येत यता विमूढः। यतो न कश्चित्वच कुत्रचित्वा धीनस्वमात्मानमलं समर्थः। विमोचितुं कामदृशां विहार क्रीडा मृगो यन्निघडो विसर्गः। ततो विधूरात् परिहृत्य धैत्या धैत्येषु संघं विषयात्मकेषु। उपेत नारायणमाधिदेवं समुक्तसङ्घैर्इषितोपवर्गः। नह्यच्युतं प्रीणयतो बह्वायासोऽसुरात्मजाः। आत्मत्वात् सर्वभूतानां सिद्धत्वादिह सर्वतः। परावरेषु भूतेषु ब्रह्मान्तस्तावरादिषु भौतिकेषु विकारेषु भूतेष्वतमहत्सु च गुणेषु गुणसां ये च गुणव्यतिकरे तथा। एक एव परो ह्यात्मा भगवान् ईश्वरो व्ययः। प्रत्यग् आत्मस्वरूपेण दृश्यरूपेण च स्वयं व्याप्य व्यापक निर्देश्यो ह्यनिर्देश्यो विकल्पितः। केवलानुभवानन्द स्वरूप परमेश्वरः। माययान्तर्हितैश्वर्य ईयते गुणसर्गया। तस्मात् सर्वेषु भूतेषु दयां कुरुत सौहृदम्। भावम् आसुरमुन्मुच्य यया तुष्यत्यधोक्षजः। तुष्टे च तत्र किमलभ्यमनन्त आद्ये किं तैर्गुणव्यतिकरात् इह ये स्वसिद्धाः। धर्मादयः किम् अगुणेन च काङ्क्षितेन सारं जुषां चरणयोरुपघायतां नः। धर्मार्थकाम इति यो विहितस्त्रिभर्घ ईक्षात्रयीनयधमौ विविधा च वार्ता। मन्येतदेतत् अखिलं निगमस्य सत्यम् स्वात्मार्पणं स्वसुहृदः परमस्य पुंसः। ज्ञानं तथेतत् अमलं दुरवापमाह नारायणो नरसखिल नारदाय। एकान्तिनां भगवतस्तदकिञ्चनानां पाधारविन्दरजसा प्लुतधेहिनां स्यात्। श्रुतम् एतन्मया पूर्वं ज्ञानं विज्ञानसंयुतम्। धर्मं भागवतं शुद्धं नारदाद्देवदर्शनात्। श्रीधैत्यपुत्रा ऊचुः प्रह्रादत्वं वयं चापि नर्तेन्यं विद्महे गुरुम्। एथाभ्यां गुरुपुत्राभ्यां बालानाम् अपिहीश्वरौ। बालस्यान्तःपुरस्तस्य महत्सङ्गो दुरन्वयः। छिन्दिनः संशयं सौम्य स्याच्छेद्विश्रम्भकारणम्। हरिः ओम् तत्सत्।